कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणये नमः। येन धौताग्रः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि नित्यजम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य वैद्यकेन योपाकरोत्तं प्रपरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवति शुद्धगणा विवृतगूढसूत्रार्थः व्युत्पन्नरूपसिद्धिः वृत्तिरेयं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियतेऽस्य ग्रन्थकारेण। ह्यः अस्माभिः स्थितिचा इति सूत्रम् अधिकृत्य विचारः क्रियते स्म। इदानीं तस्मिन्नेव सूत्रे किन्निमित्तकस्य गुणवृद्धिनिषेधकस्य विषये एवमेव निन्निमित्तकस्य गुणवृद्धिनिषेधकस्य विषये चर्चा प्रवर्तते। यत्र लकारेषु लकारस्य स्थाने विधीयमानाः ये आदेशाः भवन्ति ते लादेशाः यदि स्थानिधर्मं वहन्ति वा न वहन्ति वा इति विषये अत्र चर्चा क्रियते। अत्र चर्चायाः आस्पदं किमर्थमत्र एतद्विषयमधिकृत्य चर्चा क्रियते इति चेत् अत्र लकारः द्विविधः शास्त्रे वर्णितः। एकस्तावत् टित्तलकाराः इति एकः भेदः तावत् टित्तलकाराः इति, अपरस्तु ङिल्लकाराः इति। ङकारः इति यस्य ते लकाराः ङिल्लकाराः इति। एवं टित्तलकाराः ङित्तलकाराः सन्ति। तत्र लट् लोट् लृट् लिट् लुट् एते लकाराः टित्तलकाराः। लङ् आशीर्लिङ् विधिलिङ् इति लिङ् मध्ये पुनः प्रभेदद्वयं। तदनन्तरं लुङ् लृङ् इति एवं ङिल्लकाराश्च सन्ति। ये अत्र लकाराः ङित्तलकाराः सन्ति तत्र योऽयं ङकारः इत्संज्ञा भवति तस्य लकारस्य स धर्मः किम् अनुवर्तते वा न वा इति विषयमधिकृत्य चर्चा क्रियते। कुतः यदि ङिद्धर्मः उत्तरेषु विधीयमानेषु आदेशेषु यदि सः धर्मः अनुवर्तते चेत् तर्हि गुणनिषेधः वृद्धिनिषेधश्च प्राप्नोत्येव इति मनसि निधाय चर्चां करोति सूत्रकारः। तत्र चर्चा क्रियते ग्रन्थेऽस्मिन्। दृश्यते वा? आं महोदय। इदमेकं पश्यन्तु। किमस्ति? लकारस्य स्थाने विधीयमानाः एते आदेशाः सन्ति। एते तिप्तस्झि सिप्तस्थ मिब् वस् मस् इति परस्मैपदसंज्ञिनः। आत्मनेपदसंज्ञकाश्च त आतां झ तास् आथां ध्वम् इट् वहि महिम् इति। तत्र आत्मनेपदे महान् विशेषः नास्ति, परन्तु परस्मैपदविषये इयं चर्चा। कुतः इति चेत् अत्र ये आदेशाः भवन्ति तत्र केचन आदेशाः पिदादेशाः सन्ति, पित्संज्ञकाः भवन्ति। पकारः इति भवति। तत्र प्रथमपुरुषस्य मध्यमपुरुषस्य उत्तमपुरुषस्य च एकवचने ये आदेशाः भवन्ति, एकवचनसंज्ञकाः ये आदेशाः भवन्ति ते तावत् पिदादेशाः भवन्ति। अन्ये तावत् अपिदादेशाः भवन्ति। एवं क्रमः अस्ति वा? तिप् सिप् मिप् इति एते आदेशाः पित् आदेशाः। अन्ये च आदेशाः तस् झि थस् थ अवस् मस् इति एते आदेशाः अपित् आदेशाः। ये अपित् आदेशाः भवन्ति ते तावत् सार्वधातुकम् अपित् इति सूत्रेण ङित् भवन्त्येव।
भवन्ति वा? आम् आम् भवन्ति। हा, एवं च ते आदेशाः ङित् भवन्ति तेषां विषये चर्चा पुनः नास्ति। ये च आदेशाः पिदादेशाः सन्ति तेषां विषये चर्चा क्रियते। उदाहरणार्थं लङ्लकारः वर्तते। लङ्लकारे तस्थस्थमिपां तां तं तामः इति सूत्रेण अमादेशः भवति मिप् इत्यस्य। लङ्लकारमेकम् उच्चारयन्तु, भूधातुम् उच्चारयन्तु। भूधातोः लङ्लकारस्य रूपं किं भवति? अभवत् अभवताम् अभवन् अभवः अभवतम् अभवता अभवम् अभवाव अभवाम। उत्तमपुरुषे किं रूपम्? अभवम् इति। अभवम् इति रूपम्। अत्र मध्ये किमस्ति? लङ्लकारस्य विकरणप्रत्ययः तावत् शप् अस्ति, सार्वधातुकप्रत्ययः। इदानीं श्नु प्रत्यय श्नुविकरणकं धातुं पश्यामः। चि इति धातुरस्ति। चि इति धातोः लट्लकारे किं रूपं? चिनोति इति रूपम्। एवं वा? चिनोति इति रूपं। तस्यैव लङ्लकारे किं रूपम्? अचिनोत् इति रूपम्। अचिनोत्, अचिनुताम्, अचिन्वन् इति एवं रूपं भवति तस्य। तत्र अचिनोत् इति, तत्र अचिनोत् इत्यत्र किमस्ति? अ अडागमः, चि इति धातुः, नु इति श्नु प्रत्ययः, अन्यत् तिप् इति एकवचनम् अस्ति वा एवम्? अडागमः धातुः चि, विकरणप्रत्ययः श्नु, तदनन्तरं तिप् इति प्रत्ययः। तस्य तिप् इति प्रत्ययस्य इकारस्य इतश्च इति लोपः भवति, तु इति अवशिष्यते। इदानीं तिप् प्रत्ययमाश्रित्य श्नु प्रत्ययस्य उकारस्य गुणो भवति। नु इति नो इति जायते। इदानीं नु इति यदस्ति इदानीं नो इति रूपेण गुणरूपेण परिवर्तते। सो अचिनोत् इति अस्ति। एतद्रूपं तु सर्वैः ज्ञायते एव। इदानीं प्रश्नः क्रियते, अयं लकारः कीदृशः आसीत्? ङित् आसीत्। ङित् लकारः। आदेशाः ये भवन्ति ते स्थानिधर्मं वहन्ति। वहन्ति वा न वा? आदेशाः स्थानिवत् भवन्ति। आदेशाः स्थानिवत् भवन्ति इति चेत् एते आदेशाः किं भवन्ति तर्हि? ङित् लकारस्य स्थाने ये आदेशाः भवन्ति ते सर्वे अपि ङित् संज्ञकाः भवन्ति। अस्ति वा एवम्? इदानीम् अस्ति। एवं ङिदादेशाः यदि ङित् भवन्ति तर्हि ङिति च इति गुणनिषेधः किमर्थं नास्ति? इति प्रश्नः। अवगतं वा? अरे न तथा नास्ति, लकारस्य यत् ङिद्धर्मम् अस्ति तत् आदेशेषु नानुवर्तन्ते इति चेत् तथा किमपि अनुबन्धानाम् अनुवृत्तिः कुत्रापि न दृष्टं। सार्वधातुकत्वम् अनुवर्तते, प्रत्ययत्वम् अनुवर्तते। एवं यो धर्मः वर्तते स्थानिनः स धर्मः अनुवर्तते। एते तावत् संज्ञा खलु। ङित् ङ इति यस्य इति अनुबन्धत्वं तावत् किं भवति? धर्मः नास्ति, एतत् केवलं नामकरणं खलु। नाम तावत् न अनुवर्तते, धर्मस्तु अनुवर्तते। प्रत्ययत्वं धर्मः अनुवर्तते। आदेश सुबन्तत्वं धर्मः अनुवर्तते। पदत्वं धर्मः अनुवर्तते। प्रातिपदिकत्वम् अनुवर्तते। एवं तु स्थानिवद्भावेन भवति। एते ये संज्ञाः याः भवन्ति ताः संज्ञाः तु न अनुवर्तन्ते इति वक्तुं न शक्यते। कुतः इति चेत् इदानीं प्रत्यये कुर्मः किल? कुर्मः एवम् अस्ति संज्ञाधर्मस्तु अनुवर्तते। कुतः? इदानीम् अत्रैव पश्यामः। यदि नकारः इति यस्य सः ङित् इति लकारस्य उच्यते चेत् लङ् इति प्रत्ययः, लङ् प्रत्ययस्य किं किम् अनुबन्धकार्यं? लकारोत्तर अकारस्य लोपः अनुबन्धरूपेण, ङकारस्य च
हलन्त्यम् इति हलन्त्यम् इति सूत्रेण लोपः क्रियते। इदानीं किम् अवशिष्टं लु इति लकारे। अस्य लकारस्य ङित् इति संज्ञा अस्ति, ङकारः इति यस्य इति कृत्वा। यदि स धर्मः अथवा इयं संज्ञा यदि उत्तरेषु आदेशेषु न अनुवर्तेत तर्हि इतश्च इति लोपः शक्यते वा कर्तुम्? तिप् इत्यस्य इकारस्य लोपः क्रियते, क्रियते वा न वा? इतश्च इति सूत्रेण तिप् इति इकारस्य लोपः क्रियते वा न वा? क्रियते। क्रियते। किम् आश्रित्य क्रियते? तत्र किं निमित्तं? नित् लकाराणामेव। ङित् लकाराणामेव। यदि ङिद्धर्मः तिप् इत्यस्मिन् नास्ति चेत् अत्र इकारः लुप्यते वा? नैव लुप्यते। इत्युक्ते ङित् धर्मः अस्ति इति तु ज्ञायते। लकाराश्रितः यः ङित् धर्मः, लकारे स्थितः योऽयं ङित् धर्मः, सः उत्तरेषु आदेशेषु वर्तते इत्यत्र विवादः नास्ति। स्पष्टं ज्ञायते अत्र ङित् धर्ममाश्रित्य अत्र इकारस्य लोपः क्रियते। अचिनोत् इत्यत्र इकारस्य लोपः क्रियते। यदि ङित् धर्मः आश्रितः चेत् अयं लकारः अथवा लकारस्य स्थाने विधीयमानः आदेशः सः अपि ङित् अस्ति चेत् तर्हि कथम् अत्र गुणस्य प्रसङ्गः? अचिनोत् इत्यत्र उकारस्य ओकारादेशः कथम् इति प्रश्नः आयाति। अवगतं वा? शङ्का अवगतं वा? प्रश्नः तु अवगतं, किन्तु उत्तरं न आयाति। अस्म्यत् तदर्थमेव अत्रापि अस्म्यं। तत्र लकाराः द्विविधाः, टित्लकाराः ङित्लकाराः च इति। तत्र तिप्तज्झि इत्यादयः लकारस्य आदेशाः, स्थानिवदादेशः इति नियमात् आदेशाः स्थानिवद् भवन्ति। यद्येवं किं ङित् लकारस्य आदेशभूताः तिबादयः ङित् भवन्ति इति प्रश्नः। तस्य समाधानं तत्र दोषमपि एतैः उद्भावितं। किम्? अचिनवम् इति रूपं प्रदर्शितम्। अहम् अचिनोत् इति साधितवान्, एते अचिनवम् इति उत्तमपुरुषस्य एकवचनं प्रदर्शयन्ति। अचिनवं किं किमस्ति अत्र? अचीनु मिप्, मिप् इत्यस्य स्थाने अम् आदेशः भवति। तस्थस्थमिपां तां तं तामः इति ङित्लकाराणाम् एते आदेशाः। इत्युक्ते ङित् धर्मः आश्रितः अत्र, अतः अत्र अम्भावः क्रियते। इदानीम् अमिपरे नु इति उकारस्य गुणप्रसङ्गः। यदि मिप् स्थानिकः अयम् अम् पित् अस्ति, अथवा एवं पित् इति अङ्गीकर्तव्यं वा, अथवा ङित् स्थानिकः मिप् इति कृत्वा तमपि आदेशम् अमादेशं ङित् इति मन्तव्यं वा इति प्रश्नमाश्रित्य कथं गुणप्रसङ्गः, गुणनिषेधः खलु अत्र प्रसजेत् इति कृत्वा गुणनिषेधम् आक्षिपन्ति अत्र जनाः। तस्य समाधानं क्रियते। यासुट्परस्मैपदेषु उदात्तो ङिच्च इति एकं सूत्रं वर्तते। कृपया अष्टाध्यायीं पश्यन्तु। इदं सूत्रं कुत्र अस्ति इति। कुत्र अस्ति इदं सूत्रम्? यासुट्परस्मैपदेषु उदात्तो ङिच्च किदाशिषि झस्सिरन् इटोत् सुट्तिथोः। तृतीयस्य अध्यायस्य चतुर्थपादस्य अन्ते चतुर्थपादस्य अन्ते वर्तते 103 तस्य लस्य इति सूत्रम् अनुवर्तते। लस्य इति सूत्रं 77 इत्यतः अनुवर्तते। एतत् सम्पूर्णं पादस्य समाप्तिपर्यन्तं गच्छति। लस्य लकारस्य स्थाने लकारस्य स्थाने लकारस्य स्थाने इति लकारस्य विधीयमानाः आदेशाः विकाराः सर्वे अत्र ज्ञेयाः। एतत् सर्वं प्रकरणं, सम्पूर्णं प्रकरणं लकारविषयकम्। अत्र लिङः सीयुट् इति एकं सूत्रं 102। लिङः सीयुट्, तदस्य अनन्तरं यासुट् परस्मैपदेषु उदात्तः ङित् च इति क्रियते सूत्रमिदम्।
किम् अनुवर्तते? लिङ्गः इति अनुवर्तते, अन्यत् किमपि नानुवर्तते। लिङ्गः स्थाने किं भवति? यासुडागमो भवति। यासुट् इति आगमो भवति। लिङ्गः यासुडागमो भवति। कदा? परस्मैपदेषु। अन्यत् किं भवति? उदात्तश्च भवति। यासुट् परस्मैपदेषु उदात्तश्च भवति। अयं यासुडागमः उदात्तो भवति। अन्यत् किं भवति? ङित् च भवति। यासुडागमः लिङ्लकारस्य भवति, तत्रापि परस्मैपदेषु भवति। अन्यत् किं भवति? अयं यासुडागमः उदात्तो भवति, अयं यासुडागमः ङित् च भवति। इदानीं पुनः अहं तमेव प्रश्नम् आवर्तयन्तु अत्र। यदि लिङ् स्थानिकः अयं यासुडागमः, आगमाः तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इति एका परिभाषा वर्तते। आगमाः यस्य उच्यन्ते ते आगमाः तद्गुणीभूताः, तस्य यस्य उच्यन्ते तस्य गुणभूताः। नाम इत्युक्ते तेषाम् आगमिनां यो धर्मः भवति स एव धर्मः आगमस्यापि भवन्ति। ये धर्माः आगमिनो भवन्ति, आगमिनः भवन्ति, ते एव धर्माः आगमस्यापि भवन्ति। यदि आगमः आगमी प्रत्ययः भवति, प्रत्ययस्य विधीयमानः इडागमः सोऽपि प्रत्ययसंज्ञकः एव भवति। अङ्गस्य विधीयमानः आगमः इदानीम् अङ्गसंज्ञां लभते, अडागमः क्रियते, अङ्गस्य क्रियते। अयम् अकारः अडागमस्य अकारः सोऽपि अङ्गसंज्ञको भवति। अवगतं वा? एवम् आगमाः तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इति एका परिभाषा वर्तते। परिभाषा बलात् इदानीम् अयं यासुडागमः कस्य क्रियते? लिङ्लकारस्य ये परस्मैपदसंज्ञकाः भवन्ति आदेशाः तेषां क्रियते। इदानीं स्थानिपदादेशो नल्विधौ इति नियमात् एते परस्मैपदसंज्ञकाः अपि ङिदादेशाः एव खलु? लिङ् स्थाने विधीयमानाः परस्मैपदसंज्ञकाः तिप्तज्झि इति एते आदेशाः, ते सर्वे लिङ् स्थानिकाः इति कृत्वा सर्वे ङिदादेशाः एव। किन्तु महोदय उच्यताम्। आगमः अस्ति खलु, तत्तु आदेशः। किं? अयं तु आगमः अस्ति यासुट् इति। यासुड् आगमः, आगमस्य कः धर्मः इति उच्यते। सत्यम्, आगमस्य कः धर्मः? आगमः कं धर्मं वहति इति चेत् यदागमाः तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते। यस्य एते आगमाः भवन्ति, एते आगमाः यस्य आगमाः भवन्ति तस्यैव गुणधर्मं वहन्ते इति। इदानीं प्रत्ययस्य यदि आगमः तर्हि अयम् इडागमः प्रत्ययसंज्ञको भवति। अङ्गस्य यदि आगमः क्रियते तर्हि अङ्गसंज्ञको भवति आगमः। अङ्गस्य अयमागमः, अतः अयमागमोऽपि अङ्गसंज्ञकः। प्रत्ययस्य अयमागमः, अतः प्रत्ययः अयम् इडागमः इति एवं व्यवहारः। इदानीं यासुडागमः कस्य इति चेत् लिङ्लकारस्य। लिङ्लकारस्य अयं यासुडागमः। लिङ्गः सीयुट्, लिङ्गः यासुट्, लिङ्लकारस्य यासुडागमः। लिङ्लकारः ङित् अस्ति इति चेत् यासुडागमोऽपि ङिदेव भवति खलु? पुनः ङित् इति किमर्थं करोति सूत्रकारः? यासुट् परस्मैपदेषु उदात्तः ङित् च भवति इति किमर्थं वदति एषः? लिङ्लकारस्य विधीयमानः आगमः सोऽपि ङित् एव भवति। लिङ्लकारः ङित् अस्ति, तस्य स्थाने ये आदेशाः भवन्ति ते अपि ङित्संज्ञकाः भवन्ति। तस्य विधीयमानः आगमः सोऽपि किं भवति? ङिदेव भवति। किमर्थं यासुट् परस्मैपदेषु उदात्तो ङिच्च इति करोति इति प्रश्नः। अवगतं वा? एवं
स्वभावादेव ङिद्धर्मम् आयाति एव, पुनः ङिद्वचनं करोति सूत्रकारः। अत्र कश्चन सूत्रकारस्य अभिप्रायः वर्तते, यासुट्परस्मैपदेषु उदात्तः इति एतावता सूत्रेण सर्वं सिद्धं भवति। ङित् धर्मस्तावत् स्वाभाविकः, पुनः ङिच्च भवति इति आदिशति। किमर्थम् इति चेत् लकारस्य यत् ङिद्धर्ममस्ति तत् आदेशेषु भवन्ति, परन्तु तं धर्मम् आश्रित्य लकारस्यैव कार्यं कर्तुं शक्यते, लकारे परे पूर्वं कार्यं कर्तुं न शक्यते। अतः तिप् इत्यत्र इकारस्य तिप् इति आदेशः लकारस्य तस्यैव कार्यं कृतवन्तः। एक्साक्ट्लि अत्र आदेशाः स्थानिवत् इति भवन्ति वा? स्थानिवत् इति पदं श्रुतं वा सर्वैः? स्थानिवत् आदेशः इति श्रुतं सर्वैः। स्थानिवत् इत्यस्य को अर्थः? स्थानिना तुल्यम् इत्यर्थः, एवं वा? अयं पुरुषः रामवत् अस्ति इत्यस्य को अर्थः? रामेण तुल्यं वर्तते अस्य स्वभावः अथवा अस्य रूपं वा, अस्य वाक्पाटवं वा, अथवा किमपि किमपि तौल्यं क्रियते। रामवत्, रामवत् पुरुषः, रामवत् देवदत्तः, रामवत् कृष्णः इत्यत्र रामवत् इत्यस्य को अर्थः? रामेण तुल्यम् इत्यर्थः। तेन तुल्यं क्रिया चेद्वतिः इति एकं सूत्रं वर्तते। तद्धितप्रकरणम् एकवारं पश्यन्तु। पञ्चमाध्यायं गच्छामः एकवारं। पञ्चमाध्यायं गत्वा पुनः आगच्छामः। पञ्चमे अध्याये इदमेकं सूत्रं वर्तते। तेन तुल्यं क्रिया चेद्वतिः तत्र तस्यैव तदर्हम् प्रथमपादे अस्ति वा? प्रथमपादे शतोत्तरम् 115 सूत्रम्। मया विस्मृतमेव अस्ति। तेन तुल्यं क्रिया चेद्वतिः 114 51114। वत् इति प्रत्ययं विधीयते अस्मिन् सूत्रे। सत्यं सत्यं। वत्, स्थानिवत्, रामवत्, मथुरावत्, बेङ्गलूरुवत्, एवं सर्वं वत् इति कर्तुं शक्यते तत्र। तेन तुल्यं तृतीया समर्थात् प्रातिपदिकात् तुल्यं क्रिया इति चेत् तत्र वतिः इति प्रत्ययः भवति। रामेण तुल्यं क्रियां करोति, रामेण तुल्यं वदति, रामेण तुल्यं भाषते, रामेण तुल्यं खादति, रामतुल्यं हसति इति एतेषु रामवत् हसति, रामवत् भाषते, रामवत् लिखति, एवमेवं कर्तुं शक्यते। तेन तुल्यं क्रिया। तस्य सूत्रस्य अनन्तरम् अपरं सूत्रं वर्तते, तत्र तस्य इव इति। दृष्टं वा? तत्र तस्य इव वतिः इति अनुवर्तते। तुल्यम् इति क्रिया चेद्वतिः इति सर्वं मास्तु, वतिः इत्येव अनुवर्तते। को अस्य सूत्रस्य अर्थः? तत्र अथवा तस्य, तत्र इव अथवा तस्य इव इति अनयोरर्थयोरपि किं भवति? वति प्रत्ययो भवति। अवगतं वा? तत्र इव इत्यस्मिन् अर्थे वति प्रत्ययः, तस्य इव इत्यस्मिन् अर्थेपि वति प्रत्ययः। अत्र पश्यन्तु, लीड् मध्ये अस्ति। तत्र तस्यैव इति सूत्रात् वति निर्देशः क्रियते। तत्र इव तस्य इव इति अनयोरर्थयोः वति प्रत्ययः भवति। उदाहरणं किं? मथुरायाम् इव सृघ्ने प्रासादः इति मथुरावत् सृघ्ने प्रासादः। मथुरायाम् इव सृघ्ने प्रासादः। सृघ्न इति देशविशेषः,
मथुरा इति देशविशेषः, नगरस्य नाम। मथुरायां यथा प्रासादाः सन्ति तथा एव प्रासादाः सुर्घ्नदेशे अपि सन्ति। अतः मथुरावत् सुघ्ने प्रासादः। तत्र मथुरायाम् इति तत्र इव, मथुरायाम् इव तत्र इव इत्यस्मिन् अर्थे वति प्रत्ययः, मथुरावत्। अवगतं वा? तस्यैव तस्य इव इत्यस्य उदाहरणं रामस्य इव अर्जुनस्य धनुः। रामस्य धनुः अस्ति, एवं अर्जुनस्यापि धनुः अस्ति। अस्य अर्जुनस्य धनुः कीदृशमस्ति इति चेत् रामस्य धनुः इव अस्ति। तर्हि अर्जुनस्य धनुः रामवत् अस्ति इति वक्तुं शक्यते, तस्य इव इत्यस्मिन् अर्थे। मथुरायाम् इव इत्यत्र तत्र इव, रामस्य इव इत्यत्र तस्य इव इति तत्रैव तस्यैव इति अनयोरर्थयोः वति प्रत्ययः क्रियते। इदानीं पुनः अत्र आगच्छामः। किं भवति? ङिच्च इति क्रियते खलु? ङिच्च, ङिच्च इत्यस्य को अर्थः? ङिद्वत् इत्यर्थः। अस्ति वा एवम्? अत्र शास्त्रे कथमस्ति इति चेत् सर्वत्र वति प्रत्ययं न निर्दिशति सूत्रकारः, केवलं शब्दं निर्दिशति। वत् इति अर्थः तावत् अस्माभिः अवगन्तव्यः भवति। सर्वत्र वति निर्देशः नास्ति। यत्र यत्र अतिदेशं करोति सूत्रकारः तत्र सर्वत्र वत् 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 इति अतिदेशसूचकं वत् प्रत्ययं न निर्दिशति, वति प्रत्ययं न निर्दिशति सूत्रकारः। क्वचित् तथा एव साक्षात् ङित् कित् इति करोति। कित् इति वचनात् किद्वत् इत्यर्थः, ङित् इति शब्देन ङिद्वत् इत्यर्थः। गाङ्कुटादिभ्यो यणङित् इति करोति। यणङित् इत्यस्य को अर्थः? ङित्वत् इत्यर्थः। क्वचित् वत् निर्देशं करोति, आद्यन्तवत्, अन्तवत्, स्थानिवत् इत्यादिषु क्वचित् वति निर्देशं करोति, क्वचित् वति निर्देशं नैव करोति। तथापि अत्र वति निर्देशः अस्ति इति अवगन्तव्यम्। इदानीं ङिद्वत् इति उच्यते। ङिद्वत् इति उच्यते कुत्र? आदेशे स्थानिनो धर्मः यः वर्तते सः आदेशेऽपि भवति। कथं? स्थानिवत् इति शब्देन। यदि स्थानी ङित् अस्ति तर्हि तस्य आदेशः अपि ङिद्वत् भवति। ङिदेव न, ङिद्वत् भवति खलु? स्थानिवत्, अतः ङित्वत्। अयम् आदेशः ङित्वत् भवति। अस्मिन् वति प्रत्यये कः आश्रितः धर्मः इति चेत् षष्ठी आश्रितः। ङितः इव ङित्वत्। ङित्स्थाने यो धर्मः यः यत् कार्यं प्राप्नोति तत् तस्य आदेशस्यापि भवति। ङितः इव ङित्वत्, न तु ङिति इव ङित्वत्। ङिति परे यत् कार्यं भवति तत् आदेशे परे अपि भवति इति नास्ति नियमः। ङितः स्थाने यद् कार्यं प्राप्नोति तत्तु भवति, ङिति परे यत् कार्यं भवति तत्तु नैव भवति। अवगतं वा? षष्ठी विभक्ति सप्तमी विभक्तिः अत्र आश्रिता, सप्तमी न आश्रिता। अत्र ङितः इव ङित्वत् इति आश्रितम्। अत्र ङित्स्थाने यत् कार्यं तत्तु आदेशेऽपि भवति। ङिति परे यत् कार्यं, लङ् यदि साक्षात् लङ् प्रत्ययः आसीत् चेत् तर्हि तस्मिन् परे यत् कार्यं प्रवर्तते स्म तत् कार्यम् अत्र न भवति। ङिति परे गुणनिषेधः। ङितः स्थाने इकारलोपः, ङितः स्थाने तस्थस्तम्पाम् इति आदेशाः एते तु भवन्ति। ङित् स्थाने ये आदेशाः भवन्ति अथवा ङित् स्थाने यत् कार्यं प्राप्नोति तत्तु भवति आदेशेषु। परन्तु ङिति परे यत् कार्यं प्राप्नोति स्म तत् आदेशेषु परेषु, आदेशे अपि परे ङित् आदेशः अस्ति, तस्मिन् परे कार्यं करणीयम् इति चेत् तत्र नैव भवति। अवगतं वा?
अतः एक मिनट, इस पॉइंट को एक बार हिंदी में बता हिंदी में सकते बता हैं? देते हैं। जैसे ठीक है, ठीक है, ठीक है, ठीक है। अब जो है निद्वत, ये आदेश कर रहे हैं हम लोग। हाँ। ना हम लोग नहीं, आचार्य कर रहे हैं, सूत्रकार। हम्म। नित के स्थान में जो आदेश होते हैं वो नितवत होते हैं। साक्षात नित नहीं हो सकते, वो नितवत हो सकते हैं। तो ये नितवत जो हो रहे हैं आदेश, ये कैसा नितवत है? ये वति प्रत्यय किस अर्थ में आ रहा है? तो इसको कहा है कि ये तत्र तस्यैव, इस सूत्र में जो तत्र इव और तस्य इव, इसमें जो दो अर्थ सूत्रकार ने उल्लेखित किया है, उसमें से ये षष्ठी वाला जो अर्थ है ना, तस्य इव, वो वत प्रत्यय जो है यहाँ पर हुआ है। नित के स्थान में जो आदेश, वो भी नितवत होते हैं। तो नित के स्थान में जो कार्य होंगे वो आदेश में भी होंगे। नित के स्थान में जो आदेश होंगे वो नित के स्थान में जो कार्य होते हैं वो उसको प्राप्त होते हैं। परंतु नित के परे रहते जो पूर्व को हो सकते थे कार्य, वो यहाँ आदेश के परे रहते पूर्व को नहीं होंगे, क्योंकि यहाँ जो वति प्रत्यय है वो षष्ठ्यर्थ में लाया गया है, न तो सप्तम्य अर्थ में। सप्तम्य अर्थ में अगर लाए होते तो निति इव नित्वत ये हो सकता था। नित के परे रहते जो कार्य है वो आदेश के परे रहते भी होंगे, ये अर्थ आ सकता था। परंतु अब नित के स्थान में जो आदेश है वो होंगे, वो उसके स्थान में जो कार्य होंगे वो तो संभव हो जाएंगे, परंतु वो नित के परे रहते जो हो सकते थे वो नहीं होंगे, क्योंकि नितः इव नित्वत, न तो निति इव नित्वत। अवगतम वा? हम सार्वधातुकम अपित, वो जो सूत्र अपित सार्वधातुक नित्वत, वो अतिदेश सूत्र होता है, उसमें हम अपित सार्वधातु को नित्वत मान के हम अंग में गुण निषेध करते हैं। जी, तो जी, जी, जी। उधर तो वहां भी तत्र इव ऐसा लग रहा है। वहां इसीलिए ही इस सूत्र का निर्माण किया उन्होंने। ये सप्तम्य अर्थ जो था नित्वत, ये स्वाभाविक नहीं था लंग के आदेश में। और ये जो सार्वधातुकम अपित से जो हम नित्वत करते हैं वो शुद्ध सप्तम्य अर्थ में लाए गए हैं उसमें। अच्छा, षष्ठ्यर्थ नहीं है। वहां सार्वधातुकम अपित इस सूत्र को वहां पर मानकर हम इकार लोप या तस्थस्थमिपाम ताम तम तामह ये सब नहीं करते। वहां पर आप देख लीजिए, अगर तिप्तस्थि सिप्तस्थमिवस्मस् ये सारे आदेश है ना। हाँ, अगर सार्वधातुकम अपित कहकर हम इसको नित करेंगे, ये लट लकार के स्थान में जितने भी प्रथम पुरुष एक वचन जितने भी प्रत्यय हैं तिप सिप मिप, उनको छोड़कर वो सारे अपित हो गए। वो सारे अपित हैं तो वो सारे नित भी होंगे। अगर वो सारे नित हैं तो तस्थस्थमिपाम ताम तम तामह क्यों नहीं हो रहा है वहां पर? है ना? तो वहां नित्वत कह रहे हैं, साक्षात वो सप्तम्य अर्थ वाला। सप्तम्य अर्थ वाला नित्वत। और यहाँ जो निच्चा कह रहे हैं हम लोग, कहाँ पर आज जो लंग लकार में जो आदेश, लंग लकार के स्थान में या नित लकार के स्थान में जो आदेश होते हैं तिप्तस जी इत्यादि, वो सारे नित धर्म को आवाहन कर रहे हैं। वो कैसा कर रहे हैं? वो षष्ठ्यर्थ वाला नित्वत को कर रहे हैं, सप्तम अर्थ वाला नहीं कर रहे हैं। पर हमने जो पहले ही हमारा पहला क्वेश्चन ये था कि उसमें नित धर्म ऑलरेडी है। लिंग के लस्य के लिंग का जो नकार है आदेश में तिप्तस जी वो सब प्रत्यय आ रहा है। सो नित धर्म ऑलरेडी है। सो नित च करने से नित धर्म ऑलरेडी है, तो फिर से करने का क्या प्रयोजन? वही प्रयोजन। तो अब समाधान ये मिलेगा। अभी इसको दूसरे निच्चा कहने से क्या होगा? अब स्थानीय में जो स्थानीय के जो स्थान में जो आदेश होते हैं, वहां जो नित धर्म वाला कार्य जो है वो तो हो ही जाएंगे। इकार लोप करना या जो भी करना हो वो कार्य तो हो ही जाएंगे, परंतु उसके परे रहते पूर्व को जो कार्य हो सकते थे नित वाला,
निदाश्रित कार्य जो हो सकते थे वो नहीं हो पाते थे। अब पुनः आचार्य को पुनः कहना पड़ा कि अब ये नित भी होगा, यासुट जो होगा वो नित भी होगा। क्यों? क्योंकि इसको परे रहते पूर्व को कार्य करना है। ओके, ठीक है। तदा एतदेव प्रमाणं वा महोदय? एतदेव ज्ञापकं वर्तते। यासुट् परस्मैपदेषु उदात्तोङिच्च इति सूत्रे यासुट् स्वयं स्थानिवद्भावेन ङिदेव आसीत्। पुनः ङिद्वचनं किमर्थं करोति इति चेत् अत्र स्थानिनः ये आदेशाः भवन्ति ते ङित् धर्मं वहन्ति, परन्तु ते किं साधयन्ति इति चेत् स्वस्थाने यत् कार्यं भवति तं तु साधयन्ति, परन्तु तस्मिन् परतः आदेशेषु परतः ङिति परतः यत् पूर्वम् अस्ति कार्यस्य अवकाशः तं साधयितुम् असमर्थाः एते। अतः तत् साधयितुं पुनः यासुटं ङित् शास्ति, यासुटं ङितं शास्ति सूत्रकारः। सप्तमी अर्थमपि स्वीकरोति अत्र। सप्तम्यर्थस्य सप्तमी आश्रितं यत् कार्यं ङिति परतः यत् कार्यं तदपि अपेक्षितं विधिलिङ्लकारे। तत् साधयितुम् अथवा लिङ्लकारे, विधिलिङ् इत्येव लिङ्लकारे आशीर्लिङ्गे अपि विधिलिङ् अपि, तत्र लिङि परतः यत् कार्यम् अपेक्षितं, लिङ् इत्यत्र यत् ङित् धर्मः आसीत् तस्मिन् परतः यत् कार्यं पूर्वस्य भवति तद् न प्राप्नोति स्म, तदपि भवतु इत्यर्थं यासुटं ङितं शास्ति। यासुटपि आगमः भवति, सः ङिच्च भवति। एतद् नियमं नित् विषये एव वा? नित् विषये एव, कित् विषये नास्ति तथा? तथा नास्ति, ङित् विषये एव, ङित् विषये एव। यतोहि लकारः टित् लकाराः सन्ति, केचन ङित् लकाराः सन्ति, एतद् उभयमेव अस्ति। कित् लकाराः सन्ति वा? आशीर्लिङ् इति एकः लकारः किदस्ति, किदाशिषि इति उच्यते। तद्विषये अधिका तत्र चर्चा नैव कृता। तत्र तावत् किदादेशः किमर्थं क्रियते, किद् इति अतिदेशः किमर्थं कृतम् इति चेत् लिङ् इत्यत्र ङित् धर्मस्तु स्वाभाविकः अस्ति एव, पुनः किदाशिषि इति किद्वचनात् तस्मिन् परे आदेश अथवा कार्यसाधनार्थमेव किद्भावः किद्वत् अतिदेशः कृतः। आशीर्लिङ् इत्यस्य किदाशिषि इति सूत्रं वर्तते। अस्तु, एतत् सर्वम् अवगतं वा? यासुट् परस्मैपदेषु उदात्तोङ इच्च इत्यत्र लकारस्य ङित्वम् आदेशेषु भवति। लादेशानामेव कार्ये कर्तव्ये, लकारस्य स्थाने ये आदेशाः तेषामेव कार्ये कर्तव्ये, न तु लकारे परे कार्ये। तत् साधयितुमेव यासुटः ङिद्वचनं, लकारे परे अपि कार्यं यथा स्यात् इत्येवमर्थमेव यासुट् ङित् क्रियते। यदि तद् कुत्र क्रियते यासुडागमः? कस्मिन् लकारे क्रियते? विधिलिङ्लकारे, लिङ्लकारे क्रियते, लिङ्लकारे क्रियते। लङ्लकारे इदानीं लङ्लकारे लुङ्लकारे इदानीं लकारस्य स्थाने ये आदेशाः भवन्ति ते तु भवन्ति, तत्र यत् कार्यं प्राप्नोति तत्तु भवत्येव। इदानीं लङ्लकारे अथवा लुङ्लकारे इदानीं ङित् धर्मम् आश्रित्य गुणनिषेधः कर्तुं शक्यते वा? न कर्तुं शक्यते। गुणनिषेधः न प्राप्नोति, तदेव उच्यते। ङिति यत् कार्यं तत् लकारे ङिति न भवति। ज्ञापकस्य स्वरूपं किम्? यासुट् परस्मैपदेषु उदात्तोङ इच्च इत्यत्र ङिद्वचनं किमर्थं कृतं? यासुट् इति सूत्र, यासुट् इति आगमस्य ङिद्वचनं किमर्थं कृतम् इति चेत् आचार्यः पश्यति, किं पश्यति? ङितः यत् कार्यं तत्तु आदेशेऽपि भवति, परन्तु ङिति यत् कार्यं, ङिति परे यत् कार्यं पूर्वस्य प्राप्नोति तत्तु आदेशेषु परेषु नैव प्राप्नोति। अतः पुनः वक्तव्यं ङिति परे यासुटं ङितं कृत्वा गुणनिषेधं करोति सूत्रकारः। तेन किं ज्ञापितं? ङिति यत् कार्यं तत् लकारे ङिति न भवति इति। अवगतं वा?
अवगतं वा सर्वम्? अवगतम् अवगतम् महोदय। अवगतम् आम् अवगतं महोदय। वा? अवगतं। हा। इदानीं तत्र वृत्तिं पश्यन्तु। अचिनवम्, असुनवम् इत्यादौ लकारस्य सत्यपि ङित्वे, लकारस्य ङित्वं न निराकरोति, लकारस्य ङित्वम् अस्ति, लकारस्य आदेशेषु ङित्वम् अस्ति, तत्तु अङ्गीकरोत्येव, परन्तु सत्यपि ङित्वे यासुटः ङिद्वचनं ज्ञापकम्। यासुट् इत्यस्य आगमस्य पुनः ङिद्वचनं, यासुट् परस्मैपदेषु उदात्तो ङिच्च इति पुनः ङिद्वचनं ज्ञापकं। किं ङिति यत् कार्यं तत् लकारे ङिति न भवति इति। अवगतं वा? ङिति परे यत् कार्यं, ङिति इति सप्तमी, ङिति परे यत् कार्यं तत् लकारे परे ङिति नैव भवति। ङितः यत् कार्यं तत्तु भवति। ङितः यत् कार्यं तत् लकारस्य आदेशस्य ङिद्धर्मम् आश्रित्य इकारादिलोपं सर्वं भवत्येव। तस्तस्थं पां तां तं तामः इति एते आदेशाः अपि भवन्ति, परन्तु तस्मिन् परे पूर्वस्य किमपि न भवति। अवगतं वा? एवं च ज्ञापकम् एवं भवति। ज्ञापकम् इतः पूर्वं पठितं वा? ज्ञापकं कथं भवति इति? ज्ञापकविषये कथं कथं तत्र पठितं महोदय। पठितं वा? पित् इति विषये नेर्यपिच्च इति इत् संज्ञा सेर्यपिच्च, क्षम्यतां, सेर्यपिच्च इत्यत्र नित् अपि स्थानिवद्भावं वहति इति। ज्ञापकम् इति कश्चन आचार्यस्य व्यवहारविशेषः। श्रूयते वा? तत्र ज्ञापकम् इति आचार्यस्य व्यवहारविशेषः। आचार्यः साक्षात् नैव वदति अयं भावः मम मनसि अस्ति अथवा अयं विचारः मम बुद्धौ वर्तते इति न साक्षात् उच्चारयति। यथा सूत्रम् उच्चारयति तथा स्वभावम् अन्तर्गतं मनसि स्थितं भावं न वदति एषः। किं करोति? सूत्रे एवं कार्यम् अथवा सूत्रम् एवं रचयति येन तस्य भावस्य अवगतिर्भवति। अतः ज्ञापकांशाः विशिष्टाः भवन्ति। तत् ज्ञापकम् इति कथं साधयितुं शक्यते इति चेत् सूत्रं वा अथवा सूत्रस्य अंशो वा व्यर्थं स्यात्। सूत्रम् अथवा साक्षात् सम्पूर्णं सूत्रम् अथवा सूत्रस्य एकदेशः अथवा सूत्रस्य अंशः, तत् सः अंशः व्यर्थः भवेत्। इदानीं यासुट् परस्मैपदेषु उदात्तो ङिच्च इत्यत्र सम्पूर्णं सूत्रं व्यर्थं नास्ति, परन्तु तत्र ङिच्च इति पदं व्यर्थम् अस्ति वा? व्यर्थं किमर्थं व्यर्थम् इति चेत् स्थानिवद्भावेन सर्वे अपि आदेशाः ङिदेव सन्ति। लिङ्लकारस्य विधीयमानः आदेशः ङित् एव भवति इति ङिच्च इति वचनं व्यर्थं तत्र। एवं व्यर्थं सत् अन्यत् किमपि ज्ञापयितुम् इच्छति सः सूत्रकारः। एवं सूत्रस्य सम्पूर्णस्य सूत्रस्य व्यर्थता भवति अथवा सूत्रांशस्य वा वैयर्थ्यं जायते। वैयर्थ्यं सत् यत्किमपि अन्यम् अंशं ज्ञापयति। अरे अत्र सूत्रकारस्य अन्यः अभिप्रायः वर्तते, अत्र ङित् स्थाने ये आदेशाः भवन्ति ते तु ङित् कार्यं वहन्ति, परन्तु ङिति परे यत् कार्यं तत् आदेशेषु परे न भवति, अतः पुनः ङिद्वचनम् इति सूत्रकारस्य अनुक्तं वचनं तत्र ज्ञापितं भवति। सूत्रकारः साक्षात् नोच्चारयति ङिति यत् कार्यं तत् लकारे परे न भवति इति साक्षात् नोच्चारयति, परम् अयं भावः सूत्रकारस्य अभिप्रायभूतः वर्तते। तम् अभिप्रायं किं करोति, कथम् आविष्करोति सूत्रकारः इति चेत् एकं सूत्रं वा अथवा सूत्रांशं वा व्यर्थं कारयति, व्यर्थं सत् ज्ञापयति, व्यर्थं कारयित्वा एवं ज्ञापयति। हिंदी में जतलाना कहते हैं, वो साक्षात नहीं बताते हैं परंतु वो जतलाते हैं।
अवगतं वा? हाँ। णिति च इति सूत्रम् अत्र समाप्तिं याति। किं किं चर्चितम् अस्मिन् सूत्रे इति चेत् सप्तमी कतिविधाः, सप्तम्याः वैविध्यं दृष्टं। परसप्तमी, निमित्तसप्तमी, सतिसप्तमी, एवं विषयसप्तमी इति। तत्र लोके शास्त्रे च एतेषां नामकरणं कथं कथं वर्तते, कस्य लोके किं नामं, कस्याः शास्त्रे किं नामम् इति एतत् सर्वं तत्र दृष्टम्। अस्मिन् सूत्रे ङिति च इति सूत्रे तत्र ङिति इति सप्तमी कीदृशी सप्तमी, कीदृशा वर्तते इति सर्वं दृष्टम्। निमित्तसप्तमी एव किमर्थं, परसप्तमी किमर्थं न आश्रियते इति विषयेपि तत्र चर्चा कृता वर्तते। तदनन्तरम् उदाहरणानि, सूत्रवृत्तिः तत्र उदाहरणानि सर्वाणि दृष्टानि। तदनन्तरं गकारस्य प्रश्लेषः जयादित्यः करोति, वामनादित्यः तं निराकरोति। गकारः मास्तु इति वामनः, अन्यथा तत् सर्वं साधयति। तत्र इकः स्थाने एव गुणवृद्धिः, अन्यत्र इदं सूत्रं नैव प्रवर्तते इत्यादि विषयमपि तत्र उदाहरणत्वेन दृष्टम्। एकं वार्तिकं दृष्टं, मृजेरजादौ सङ्क्रमे विभाषा वृद्धिरिष्यते इति, परिमृजन्ति परिमार्जन्ति इति एतद्रूपद्वयं साधयितुम् एकं वार्तिकमपि अत्र अस्ति इति दृष्टम्। अन्ते लकारस्य स्थाने एते आदेशाः भवन्ति, लादेशेषु ये लकारस्य ङित्वं यदस्ति तत् अनुवर्तयति वा तत् अथवा नानुवर्तयति वा, तत् अयं ङिद्धर्मः अनुवर्तते वा न वा इत्यादि विषये तत्र ज्ञापकम् इत्यादिकं सर्वं दृष्टम्। तत्र दोषः कुत्र भवति, अचिनवम् अचिनोत् इत्यादिषु कः दोषः, तस्य वारणं कथम् इत्यादि सर्वं दृष्टम्। एवं वा? यस्य सूत्रस्य विषये एकस्मिन् सूत्रे एते विषयाः तत्र चर्चिताः भवतु वा? इदानीम् अन्यत् सूत्रम्, अपरं सूत्रं पश्यामः। दिधिवेवीटाम्। दिधिवेवीटाम् इदम् एकं सूत्रं। किं करोति इदं सूत्रम्? इदमपि गुणवृद्धिनिषेधं करोति। गुणवृद्धिनिषेधकं सूत्रमिदं। कस्य? दीधिङ् इति धातोः, वेवीङ् इति धातोः, इट् इति आगमः इति एतेषां किं न भवति? वृद्धिर्न भवति। दीधि इति धातोः वृद्धिर्न भवति, गुणोऽपि न भवति। वेवीङ् इति धातोः गुणवृद्धिः न भवतः, इडागमस्य च गुणवृद्धिः न भवतः। दीधिङ् दीप्तिदेवनयोः इति धातुः, वेवीङ् वेतिनातुल्ये, वा इति धातुः वर्तते, वाग् इति गन्धनयोः इति तत्समानं। तस्य वा इति धातोः यो अर्थः तेन तुल्यं वेवीङ् इति धातोरपि अर्थः। वा इति वेति, वेतिना तुल्ये, वा इति धातोः यो अर्थः स एव अर्थः वेवीङ् इत्यस्यापि। वेवीङ् गतिगन्धनयोः इत्येव। एतौ छान्दसौ धातु, नाम एतयोः प्रयोगः तावत् लोके नास्ति। एतयोः धातोः प्रयोगः तावत् लोके नास्ति। दीधिङ् वेवीङ् इति एतेषां प्रयोगः तावत् लोके नास्ति, वेदेषु क्रियते, छन्दसि भवति। इट् इति आगमः क्रियते, स्वीक्रियते अत्र, न तु इट किटकटी गतौ इति एकः धातुरपि वर्तते। भ्वादिगणे इट इति धातुर्वर्तते, एटति इति रूपं तस्य। इट इति धातुर्वर्तते, तस्य धातोः ग्रहणं नास्ति, अपि तु अत्र इडागमस्य ग्रहणम्। इट् इति आर्धधातुकस्येड् बलादेः इति इडागमः यः क्रियते शास्त्रे, प्रत्ययस्य इडागमः क्रियते बलादेरार्धधातुकस्य, तस्य इडागमस्य अत्र ग्रहणम्। एवं च दीधिङ् इति एकः धातुः, वेवीङ् इति अपरः, इडागमः इति एतेषां गुणवृद्धिः न भवतः इति सूत्रार्थः। क्षम्यताम्, इट गतौ इति धातु किमर्थम् इट किट कटी गतौ इति, किट कटी त्रयाणां धातूनाम् एक, नाम त्रयाणां धातूनाम् एक एव अर्थः। इट किट कटि इ
चतुर्णां धातूनां क्षम्यताम् इट किट कटि इ इति एतेषां धातूनां गतिः इति अर्थः। इटगतौ किटगतौ कटिगतौ ईगतौ इति वक्तव्ये इटकटिकटि इ गतौ इति वदति सः। परन्तु अत्र अस्मिन् सूत्रे तु इट इत्येव इट इति धातुं इट इति विषयं कर्तुं शक्यते। इट इति धातुः अत्र विषयः तावत् इट। अयम् इट धातुषु दृष्टः आगमोऽपि दृष्टः। अयम् इट इति शब्दस्य श्रवणं कुत्र कुत्र कृतम्? इट इति ध्वनेः श्रवणं कुत्र कुत्र कृतं? धातुपाठेऽपि कृतं श्रवणम्। एवं इडागमः अपि श्रुतः। इट् इति आगमः, इट् इति धातुः। अत्र कः स्वीकरणीयः? धातुः वा अथवा आगमो वा इति चेत् आगमः इति क्रियते, अथवा उभयं वा इति चेत् अत्र उभयं न, अपि तु उसका कोई ज्ञापकम, उसका ज्ञापकम अभी बताते आगम। जी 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 है जी। अब इदानीं प्रश्नः क्रियते। इदानीं दीधि वेवि इट् इति एते सन्ति खलु शब्दाः। दीधि वेवि इट् इति द्वन्द्वसमासः क्रियते। दीधिं च वेविं च इट् च इति दीधि वेवि इट् इटः तेषां दीधि वेवीटाम् इति द्वन्द्वसमासः, इतरेतरे योगद्वन्द्वसमासः क्रियते। इदानीं प्रश्नः आयाति, दीधि वेवि इति यत् पदं वर्तते तत्र दीधिङ् इति एकः धातुः, दीङ् धीङ् इति धातुद्वयं, वेविङ् इति एकः धातुः, वे वि इति धातुद्वयम्। एवमपि पदविभागः कर्तुं शक्यते। लिखन्ति वा सर्वे कृपया? कृपया लिखन्तु। दीधि वेविङ् इति लिखन्तु। दीधिङ् इति एकं पदं, वेविङ् इति अपरं पदम्। इदानीं दीधिङ् इति अस्ति खलु, तमपि विभागं कर्तुं शक्यते। दी धी, वेवि इत्यत्र वे वि, इदानीं दी इति धातुः वर्तते वा? दी इति धातुः अस्ति कुत्र? दीङ्क्षये इति धातुर्वर्तते। एवमेव धीङ् अनादरे इत्यपि धातुर्वर्तते। वे इति अस्ति, तत्र वे इत्यस्य वे तन्तुसन्ताने इति धातुर्वर्तते। तदनन्तरं वि इति गतिः, खादनासन इति बहवः अर्थाः उक्ताः। तत्र वि इति एकः धातुर्वर्तते। इदानीं दी धी वे वि इति धातुद्वयम् अपि स्वीकर्तुं शक्यते, दीधिङ् वेविङ् इति, अथवा दी धी वे वि इति चतुर्णां धातूनामपि ग्रहणं कर्तुं शक्यते। इदानीं किं करणीयम्? अत्र चतुर्णां धातूनाम् अङ्गीकारः अथवा अत्र अर्थः संग्रहणीयो वा, अथवा धातुद्वयस्य संग्रहः कार्यो वा? दीधिङ् वेविङ् इति अवगन्तव्यं वा, अथवा दी धी वे वि इति चतुर्णां धातूनाम् अत्र संग्रहः अस्ति इति अर्थः ग्राह्यो वा इति प्रश्नः आयाति। एतेषां चतुर्णां ग्रहणं कुतः न भवति इति। एवमपि द्वन्द्वसमासः कर्तुं शक्यते। दी च धी च वे च वि च इति, अथवा विसर्गं योजयित्वा दीः च धीः च वेश्च वीश्च इति कृत्वा दीधि वेविङ् इति अपि कर्तुं शक्यते। शक्यते वा न वा? शक्यते। तर्हि दीधि वेविङ् इति कथं भवता अर्थापितं? दीधिङ् दीप्तिदेवनयोः, वेविङ् वेतिना तुल्ये इति अर्थः कथं भवता व्याख्यातः इति प्रश्नः क्रियते। तस्य समाधानं किं समाधानं? यदि एतेषां चतुर्णां धातूनां ग्रहणम् अभीष्टं स्यात् सूत्रकारस्य,
तर्हि असन्देहार्थं किं करिष्यति सः? वि वे धीधीटाम् इति करिष्यति। इदानीं दीधीवेवि इति एवम् उच्चार्य तत्र सन्देहः यदि चेत् भवति तर्हि असन्देहार्थं किं करिष्यति सूत्रकारः? यथा असन्देहः स्यात् तथा करिष्यति। असन्देहः कदा भवति? यदा एवं सूत्रनिर्देशः भवति, वीवे धीधीटाम् इति यथा करिष्यति चेत् तर्हि इदानीं सन्देहः भवति वा? न भवति। साक्षात् असन्देहः, सर्वथा असन्देहः। अत्र वेवी इति धातुर्वर्तते, वीवे इति धातुर्नास्ति। तेन अत्र वि इति एकः धातुः, वे इति अपरो धातुः। दीधीङ् इति धातुर्वर्तते, धीदी इति धातुर्नास्ति। तेन धी इति पृथक् धातुः, दी इति पृथक् धातुः इति साक्षात् अवगन्तुं शक्यते एव। असन्देहार्थम् एवं कुर्यात् सूत्रकारः, तथा न करिष्यति सः। यदि चतुर्णां धातूनां ग्रहणम् अभीष्टं स्यात् सूत्रकारस्य, तर्हि असन्देहार्थम् एवं कुर्यात् सूत्रकारः, तथा न करोति। सन्देहमेव स्थापयति। तर्हि किं करणीयम् इदानीम् इति चेत्, इदानीं सन्देहः अस्त्येव, तस्य वारणं कथं करणीयम् इति चेत् अवयवप्रसिद्धेः समुदायप्रसिद्धिः बलीयसी इति एकः न्यायः वर्तते। अवयवप्रसिद्धिः समुदायप्रसिद्धिः इति प्रसिद्धिद्वयं दर्शितं लोके। अवयवानामपि प्रसिद्धिर्वर्तते, अवयवाः अपि प्रसिद्धाः, एवं समुदायोऽपि प्रसिद्धः। अनयोर्मध्ये कस्य प्रसिद्धः नाम? प्रसिद्धः फेमस्, तदेव अर्थः वा? स एव अर्थः प्रसिद्धः, सम्यक् ज्ञातः, सम्यक् सिद्धः, प्रकर्षेण सिद्धः। प्रकर्षत्वं कथम् इति चेत् सर्वैः अङ्गीकृतं, सर्वैः ज्ञातं, पुनः व्याख्यानाम् इत्यादिकं नापेक्षितम् इति प्रसिद्धत्वस्य अर्थः। इदानीम् अवयवः अपि प्रसिद्धः लोके, एवं समुदायोऽपि प्रसिद्धः। एकस्मिन् प्रसङ्गे यदि अत्र अवयवस्य प्रसिद्धस्य अवयवस्य ग्रहणं कर्तव्यं वा अथवा प्रसिद्धस्य समुदायस्य ग्रहणं कर्तव्यं वा, कः अत्र कस्य ग्रहणम् अत्र बलवत् भवति इति चेत् अवयवप्रसिद्धेः अपेक्षया समुदायप्रसिद्धिः बलीयसी भवति। इदानीं वे वि इति अवयवाः अपि प्रसिद्धाः, दी धी इति अवयवाः अपि प्रसिद्धाः, समुदायोऽपि प्रसिद्धः, दीधीङ् इति, वेवीङ् इति। समुदायप्रसिद्धिः बलीयसी वा अवयवप्रसिद्धिर्बलीयसी वा इति चेत् समुदायप्रसिद्धिर्बलीयसी। अवयवप्रसिद्धेः अपेक्षया समुदायप्रसिद्धिर्बलीयसी इति न्यायात् किं करिष्यति सूत्रकारः? अत्र समुदायस्य एव ग्रहणं कर्तव्यं, न तु केवलस्य अथवा न तु केवलानाम्। अवगतं वा? दीधि वेवि इति चतुर्णां धातूनां ग्रहणं नास्ति, अपि तु धातुद्वयस्य, दीधीङ् इति धातुः, वेवीङ् इति धातुः, एतयोरेव ग्रहणं कर्तव्यं, न तु चतुर्णां। जो चार धातु है वो अवयव रूप से ग्रहण किए हैं, और जो दो धातु है वो समुदाय है, ऐसा। एग्जैक्टली। वेवी जो है ये समुदित है, और उसके जो वे वो भी प्रसिद्ध है, वी वो भी प्रसिद्ध है अवयव के रूप से। हाँ, अवयव से प्रसिद्ध जो है या उसको ग्रहण करने चाहिए, या जो समुदाय के रूप से प्रसिद्ध है या उसको ग्रहण करने चाहिए। तो हमें वो समुदाय का जो प्रसिद्धि है उसी को ग्रहण करते हैं, समुदाय रूप से जो प्रसिद्ध है उसी को ग्रहण करते हैं। ये लौकिक का कोई उदाहरण है? अवयव प्रसिद्ध है, समुदाय प्रसिद्ध है। लौकिक उदाहरण, हाँ, जैसे आप कहें सेना आ रही है या सैनिक आ रहे हैं,
अब सैनिक जो है ये अकेला भी प्रसिद्ध है, सेना में रहते हुए भी प्रसिद्ध है। तो सैनिक आ रहे हैं, इसका मतलब क्या होगा, हम किसको लेते हैं वैसे? जो पूरा समुदाय के साथ है उसी को लेते हैं, बटालियन, है ना। अकेले भी सैनिक घूम फिरा करते हैं, ऐसे घुमा करते हैं इधर उधर, परंतु उसको हम स्वीकार करते नहीं है। अगर कहते हैं कि सैनिक आ रहे हैं तो हम क्या समझते हैं वैसे, बुद्धि में सहजता से क्या भाव आता है उसमें? हमें ऐसा लगता है कि वो सारे हथियार लेके साक्षात सैनिक का एक पूरा सेना आ रही ग्रुप है। है, पूरा सेना आ रही है, ऐसे ही समझते हैं। तो अवयव प्रसिद्धि भी है, ऐसे नहीं कि हम सदा सैनिक को हम एक ग्रुप में ही देखा था, ऐसे नहीं है, अकेले भी हमने देखा उनको। उसके बावजूद हम स्वीकार तो उसी को करते हैं। झटिति मन में ये भाव तभी उत्पन्न हो जाता है कि सैनिक आ रहे हैं, तो इसका मतलब एक सेना, एक टुकड़ी उसकी सेना की जो ग्रुप है वो आ रहा है। तो ऐसे तो अवयव प्रसिद्ध है समुदाय। और भी अगर कोई अच्छा उदाहरण मिलता तो मैं ढूंढ के बताऊंगा आपको। ओके ओके ओके, भवतु। आपको भी अगर सूझेगा तो आप बिल्कुल सूचित कर सकते हैं। भवतु। तो एवं च अवयव प्रसिद्धिः अपि अस्ति, समुदाय प्रसिद्धिः अपि अस्ति। अनयोर्मध्ये कस्य ग्रहणं कर्तव्यम् इति चेत् समुदायस्य ग्रहणं कर्तव्यं। समुदाय प्रसिद्धिः बलीयसी, अतः दीधि वेवी इति चतुर्णां ग्रहणं नैव कर्तव्यम्, अपि तु दीधिङ् इति धातोः वेवेङ् इति धातोश्च ग्रहणं कर्तव्यम् इति एतत्तु अवगतम्। एकः प्रश्नः इदानीं महोदय, उच्यताम्। एतत् सर्वं न्यायशास्त्रे अस्ति वा? कुत्र अस्ति एतादृशः न्यायः? लौकिकन्यायाः तद् न्यायशास्त्रे नास्ति। न्यायशास्त्रं तु किमपि अन्यदेव चर्चयति। न्यायशास्त्रे अन्यदेव विषयः, तर्कशास्त्रविषयः अन्यः एव। अयं तावत् लौकिकन्यायाः सर्वन्यायमूलं महाभाष्यम्, एतत् तत्र चर्च्यते। महाभाष्ये एतत् सर्वं चर्चितं वर्तते। लौकिकन्यायाः। महोदय, मम एकः प्रश्नः अस्ति न्यायविषये एव। अर्के चेन् मधुविन्देत पर्वतं किमर्थं व्रजेति इति न्यायस्य अर्थः कः? अर्कः इत्युक्ते कः? अर्कः कः सः वर्तते खलु, एक्क इति कन्नडभाषायां वदन्ति। किं महोदय? एक्कद गिड इति वदन्ति कन्नडभाषायाम्। एक्क तदेव अर्क इति उच्यते। अहं सूर्यः इति चिन्तयन्ती आसम्। न अर्कः सूर्यः नास्ति। अर्क इति तस्य नाम। अयं अर्क सार वा? न, सः अत्र कर्णाटकदेशे एक्क इति वदन्ति, नाम गणपतिपूजनं बहुधा कुर्वन्ति तस्य। अद्य रथसप्तम्यामपि कुर्मः। सत्यम्, अद्य तस्य उपयोगः वर्तते। अद्य तस्य उपयोगः वर्तते। पेड़ का नाम है ना, अर्क पेड़ का नाम है, और वो ज्यादा बड़ा नहीं होता है, वो उसका वृक्ष नहीं बन जाता है, वो पेड़ ही रहता है। हाँ, अर्के यदि मधुविन्देत तर्हि इत्युक्ते को अर्थः, वृक्षारोहणमपि नापेक्षितं, तत्तु वृक्षः नैव जायते खलु अर्कः। अत्यन्तं हस्तं प्रसार्य तत्र मधुग्रहणं कर्तुं शक्यते। आरोहणम् अवरोहणमपि नापेक्षितम्, अनायासेन अर्के क्वचित् यदि अर्के विन्देत पर्वतं किमर्थं व्रजति? यदि अनायासेन कार्यसिद्धिर्भवति चेत् किमर्थम् आयासं करिष्यति, नाम आयासेन किमर्थं साधयन्ति इति। तत्र विद्यालये इत्युक्ते सवर्णदीर्घः भवति वा उत ओमाङ्गोश्च भवति वा इति चर्चायाम् एतद् न्यायं। धन्यवादः। Means what is easily available, you should not take more efforts for that. Is it so? एवमेव। अर्के वो न्याय का मतलब एक अर्क, न्याय फिर से बताइए सर। यदि अनायास से ही कार्य सिद्धि हो सकता है, कार्य की सिद्धि अगर अनायास से हो रहा हो, उसको हम घुमा फिरा के उसको और परिश्रम के साथ साधित करने की जरूरत नहीं है। अर्के यदि मधु विन्देत, अर्क पेड़ में यदि आपको मधु मिल सकता है
हाँ और उसको प्राप्त करने के लिए आपको पर्वत का आरोहण करने की जरूरत नहीं है। वैसे तो हाँ पर्वत के ऊपर तो मिल ही जाएगा आपको, पर्वतारोहण करेंगे तो वहां तो मधु मिल ही सकता है आपको। परंतु अगर आपके भाग्यवश में कोई अर्क पेड़ में ही आपको मधु मिल रहा हो तो आप क्यों पर्वत का आरोहण कर रहे हैं? तो यदि यदि मधु मधु यदि मधोः प्राप्तिः यदि अर्के एव भवति तर्हि किमर्थं पर्वतं व्रजन्ति जनाः? किमर्थं तत्र आयासपूर्वकं साधनं किमर्थं कुर्यात्? अनायासेन यदि सिद्ध्यति कार्यं किमर्थम् आयासपूर्वकं करिष्यति? अयमेव भावः तत्र आञ्जनेयेनापि तत्र सुन्दरकाण्डे चिन्तितः। तत्र अयम् आञ्जनेयः चिन्तयति किमिति, इदानीं सीतादर्शनं तु जातं, सीतां दृष्टवान् सः। इदानीं सः चिन्तयति मम नियुक्तिः किमर्थं मम नियुक्तिः कार्ये किमिति जातम् इति चेत् सीतादर्शनं कर्तव्यं, सीताम् अन्वेषणीयं, सीतान्वेषणं करणीयम् इति कृत्वा मां प्रेषितवन्तः सर्वे। सीता इदानीं दृष्टा, इदानीं प्रतिगन्तव्यं वा अथवा किमपि वार्तालापः करणीयो वा? यदि वार्तालापः क्रियते चेत् तर्हि सा मां रामदूतम् इति मन्येत भवतु, तर्हि मन्यते चेत् चिन्ता नास्ति। यदि न मन्यते, रामदूतः नास्ति अयमपि राक्षसः एव इति मत्वा यदि उच्चैः उद्घोषं करिष्यति चेत् तर्हि सर्वे जागृताः भवन्ति राक्षसाः। ते मां गृह्णन्ति, बध्नन्ति, एवं ताडयन्ति। पुनः सीताभिषेकं वृत्तान्तं रामस्य कः नयेत्? एतत् सर्वम् अनायासेन कार्यं सिद्धम्। इदानीं सीतादर्शनं तु जातं, किमर्थम् अत्र परिश्रमः कार्यः इति चिन्तयति सः। अयमेव भावः। अर्के चेत् मधुबिन्देत, किमर्थं पर्वतं व्रजेत्? इदानीं सा एव सीता इति तु सर्वथा सिद्धं। पुनः सीतामेव पुनः गत्वा सीतां प्रति भवती सीता एव वा अन्या अस्ति वा इति किमर्थं प्रश्नः करणीयः इति तस्य मनसि भवति प्रश्नः। पुनः सः चिन्तयति यदि नैव क्रियते चेत् तर्हि अनर्थाः भवन्ति इति कृत्वा सः अग्रे गच्छति। सः भवतु, रामायणस्य चर्चा मास्तु इदानीं। सः एवं कुत्र स्म? अवयवप्रसिद्धेः समुदायप्रसिद्धिर्बलीयसी इति। इदानीम् इट इति धातुः ग्रहणं कर्तव्यं वा अथवा इट इति आगमस्य ग्रहणं कर्तव्यं वा इति चर्चा पूर्वम् आगतमासीत्। आरम्भे, सूत्रस्य आरम्भे अत्र द्वयोः धातवोः ग्रहणम्, इट् इति आगमस्य ग्रहणम् इति। परन्तु साहचर्यनियमः इति कश्चन नियमः वर्तते लोके। साहचर्यनियमः इति कोऽयं नियमः इति चेत् सहचरति इति साहचर्यः। सह इत्युक्ते टुगेदर्, साथ। सहचरति इति साहचर्यम्। इदानीं धातूनां साहचर्यं कस्य वर्तते? इट्। धातोः साहचर्यम् इट् इति शब्दस्य वर्तते। धातु साहचर्यं नाम सहचरति। कः सहचरति? यः तुल्यजातीयो भवति सः एव सहचरति। यदि अतुल्यजातीयः भवति तर्हि सः सहचरणं नैव करिष्यति। अस्ति वा एवं? लोके तथा दृष्टं वा? ये तुल्यमनस्काः भवन्ति ते सहचरणं करिष्यन्ति। ये तुल्यमनस्काः न सन्ति ते पृथक् पृथक् गच्छन्ति, नैव सहगमनं करिष्यन्ति। एवं वा? यदि अयम् इट इति धातुः नास्ति चेत् तर्हि कथं सहगमनं? धातुभ्यां सह इट् इति शब्दस्य सहचरणं कथं क्रियते? यदि इट् इति पदं धातुभ्यां सह क्रियते तर्हि साहचर्यात् अयमपि तुल्यजातीयः एव स्यात्। इट् धातुरेव स्यात्। कथम् इट् इति आगमः परिगृह्यते इति प्रश्नः। दीधीदेव्योः साहचर्यात् इट गतौ इति धातुग्रहणं किमर्थं न?
यदि एतौ धातु कौतौ दीधी वेविङ् तर्हि इड् अपि धातुरेव स्यात् साहचर्यम् अस्ति इति कारणेन साहचर्यनियमात् तस्य समाधानं क्रियते। अस्ति साहचर्यं, साहचर्यात् इट् धातुरेव ग्रहणं कर्तव्यं, परन्तु प्रसिद्धिः कस्य अस्ति? इट् इति शब्द श्रवणादेव साक्षात् प्रथमं कस्य स्फोरणं भवति बुद्धौ इति चेत् इट् इति आगमस्यैव। कुतः इति चेत् बहुत्र दृष्टः आगमः, धातुस्तु न सर्वत्र दृष्टः। आगमः प्रचुरप्रयोगम् अर्हति, अस्ति वा एवं? सर्वेषां प्रत्ययानाम् आर्धातुकानां प्रत्ययानां मध्ये इडागमस्य दर्शनं भवति वलादीनां। यः कोऽपि वा भवतु धातुः, प्रत्ययाः अधिकाः सन्ति, सर्वेभ्यः धातुभ्यः एते प्रत्ययाः सम्भवन्ति, तत्र सर्वत्र इडागमस्य प्रसक्तिर्भवति। इडागमः बाहुल्येन दृष्टो वा लोके, इट धातुः बाहुल्येन दृष्टो वा लोके? इडागमः। अतः प्रसिद्धत्वात् इडागमस्य प्रसिद्धिः यस्य अधिकं वर्तते, अधिका वर्तते, तस्य एव ग्रहणं क्रियते। प्रसिद्धेः अतिशयात् न अत्र धातोः ग्रहणम्। आगमः हि, आगमो हि धात्वपेक्षया प्रसिद्धतरः। अतः अधिकः प्रसिद्धः इडागमः इति कृत्वा आगमस्य ग्रहणं कृतम्। अन्यदपि कारणं वर्तते। अत्र दीधी वेवीटाम् इति इटाम् इति इट् पदस्य अन्ते न्यासं करोति। सूत्रे सूत्रे इट् शब्दस्य स्थानं कुत्र अस्ति? द्वन्द्वसमासस्य अन्ते वर्तते। दीधी वेवी इट् इति एवमस्ति। यदि द्वन्द्वसमासः तुल्यजातीयानां मध्ये अस्ति इति मन्यामहे तर्हि किं करिष्यति सूत्रकारः? अल्पाच् तरम् इति एकं सूत्रं वर्तते। द्वन्द्वसमासे किं भवति? यत् अल्पाच् भवति तत् पूर्वं निपतति। दीधी इत्यत्र कति अच् सन्ति? अच् द्वयं, दीधी वेवी। इट् इत्यत्र कति? एकमेव, एकम्। तर्हि अल्पाच् कः भवति? दीधी भवति वा, वेविङ् भवति वा, इड् भवति वा? इट्। अल्पाच् तरम् इत्युक्त्वा इट् शब्दस्य आदौ स्थानं स्यात्, इट् इति शब्दस्य स्थानम् आदौ स्यात्, परन्तु सूत्रकारः किं करोति? अन्ते उपन्यासं करोति। इट् इति शब्दस्य स्थानम् अन्ते दीयते तस्य। किमर्थम् इति चेत् अयं भिन्नजातीयः, अतः पृथग् अन्ते तिष्ठति। अवगतं वा? अयम् इट् इति पदम् आगमः, अतः धातु मध्ये अथवा धातोः पुरतः स्थातुं न शक्यते, अतः अन्ते स्थापयति। भिन्नजातीयः अयम् इट् इति सूचयितुम्। यदि तुल्यजातीयानां द्वन्द्वसमासः तर्हि अल्पाच् तरत्वात् पूर्वनिपातश्च कुर्यात्, तथा अकरणात् न अयं धातुः। एकस्तावत् प्रसिद्धः इडागमः प्रसिद्धः न तु धातुः। प्रसिद्धत्वात् प्रसिद्धतरत्वात् आगमस्य ग्रहणं कर्तव्यम्। अपरः हेतुः तावत् स्थाननिर्देशः, यत्र यस्मिन् स्थाने तस्य निर्देशः अपेक्षितः तत् स्थाने अकृत्वा अन्यत्र उपन्यासकरणं सूत्रकारस्य तदपि ज्ञापयति। अत्र अयम् इकारः भिन्नजातीयः, इट् इति भिन्नजातीयस्य ग्रहणं न तु धातोः इति। अवगतं वा? दीधी वेवी इटाम्। इदानीं वृत्तिं पश्यामः। दीधीवेव्योः इटः च ये गुणवृद्धिः प्राप्नुतः ते न भवतः इति अस्य सूत्रस्य वृत्तिः। दीधीवेविङ् इति धातोः इट् इति आगमस्य च ये गुणवृद्धिः प्राप्नुतः ते न भवतः। उदाहरणम् आदीध्यनम्। आ इति उपसर्गः, दीधी प्लस् अनम्, अत्र गुणः नैव भवति। आदीधयनम् इति न भवति, आदीध्यनम् इत्येव भवति। आदीध्यकः, आवेव्यनम्, आवेव्यकः। इटः खल्वपि कणिताश्वः, रणिताश्वः।
कणिता रणिता इति लुट्लकारस्य रूपमिदं, न तु त्रिच् प्रत्ययस्य। कणिता कणितारौ कणितारः, कणितासि कणितास्थः कणितास्थ, कणितास्मि कणितास्वः कणितास्मः। श्वः इति पदं किमर्थम् उपन्यस्तं? भविष्यत्कालसूचनार्थम्। लुट्लकारः अनद्यतने लुट् इति सूत्रम्। अद्यतन भविष्यत्कालः अनद्यतन भविष्यत्कालः इति भविष्यत्कालः द्विधा विभक्तः। तत्र अनद्यतने भविष्यति काले लुट्लकारस्य प्रयोगः भवति। भविष्यत् सामान्ये लृट् लकारस्य प्रयोगः भवति। करिष्यति करिष्यतः करिष्यन्ति इति एतत् सर्वं कुत्र? भविष्यत् सामान्ये। अनद्यतन भविष्यत् काले लुट् लकारस्य प्रयोगः कर्तव्यः। श्वः, परश्वः, प्रपरश्वः इत्यादिषु कस्य लकारस्य प्रयोगः कर्तव्यः? लुट् लकारस्य। लुट् लकारस्य, अनद्यतने लुट् इति। अतः भविष्यत्कालसूचनार्थं श्वः श्वः इति पदम् उपन्यस्तं। नो चेत् कणिता इति पदस्य श्रवणात् त्रिच् प्रत्ययान्तं पदं स्यात् इति भ्राम्येत् कश्चन। तद् भ्रमनिवारणार्थं श्वः इति पदं। महोदय अत्र इडागमः निमित्तः शतासि लुटोः इत्यत्र स्तास् इति आगमः भवति किल लुट् लकारस्य, तदेव निमित्तं वा? शतासि लुटोः तदेव शतासि लुटोः इति तास् प्रत्ययः भवति। आर्धधातुकस्य इड्वलादेः इति इडागमः। इडागमः पश्यामः कथम् इति पश्यामः। प्रथमस्य डारोरसः इति आदेशः पश्यामः। वृद्धि इटः न सम्भवति इति लघुपदगुणस्य अत्र प्रतिषेधः। कणिताश्वः रणिताश्वः इत्यत्र इडागमस्य वृद्धिप्रसङ्गः कुत्रापि नास्ति। तत्र यदि प्राप्नोति तर्हि गुणस्य प्रसक्तिरेव वर्तते। आदिध्यनम् आदिध्यकः, आवेव्यनम् आवेव्यकः इति गुणस्य एकम् उदाहरणं, वृद्धिनिषेधस्य एकम् उदाहरणं प्रदर्शितं। कणिताश्वः रणिताश्वः इत्यत्र गुणस्य केवलस्य उदाहरणं प्रदर्शितं, वृद्धिनिषेधस्य उदाहरणं नैव प्रदर्शितं। किमर्थम् इति चेत् तत्र प्रसक्तिरेव नास्ति वृद्धेः। वृद्धिः इटः न सम्भवति, इटः स्थाने वृद्धिप्रसङ्गः नैव सम्भवति। अतः लघूपधगुणस्यैव प्रतिषेधः अत्र उदाहरणरूपेण प्रदर्शितः इति वदति वृत्तिकारः। उदाहरणानि पश्यन्तु। आदिध्यनम् आवेव्यकः। आदिध्यनम् इत्यत्र किं किमस्ति? आङ् उपसर्गपूर्वस्य दीधि इति धातोः ल्युट् प्रत्ययः क्रियते। ल्युट् प्रत्ययस्य अनादेशः क्रियते युवोरनाको इति सूत्रेण। इदानीम् अन् प्रत्यये परे दीधि इति ईकारस्य सार्वधातुकार्धधातुकयोः इति गुणप्रसङ्गः जातः। तस्य निषेधः क्रियते केन सूत्रेण? दीधि वेवीटाम् इति सूत्रेण निषेधः क्रियते। निषिद्धे गुणे किं भवति? इयङ्गादेशः प्राप्नोति। अचिष्टधातुभ्रुवां योर्यङ्गुवङ्गौ इयङ्गादेशः प्राप्नोति। तमपि बाधित्वा एरनेकाचो असंयोगपूर्वस्य इति यणादेशः पुनः भवति। गुणे निषिद्धे इको यण् चेति यण् प्राप्नोति, तं बाधित्वा इयङ् प्राप्नोति, इयङपि बाधित्वा पुनः यणेव भवति अन्येन सूत्रेण। एरनेकाचो असंयोगपूर्वस्य। एः इत्युक्ते इवर्णान्तस्य अङ्गस्य। कीदृशस्य इवर्णान्तस्य अङ्गस्य? अनेकाचः, यस्मिन् अधिकाः सन्ति, अच्, अनेकाः अच्। तादृशस्य अङ्गस्य, अनेकाचः अङ्गस्य इवर्णान्तस्य। अन्यत् किं लक्षणं तत्र अपेक्षितम्? असंयोगपूर्वस्य। इकारात् पूर्वं संयोगः न स्यात्। असंयोगपूर्वस्य इकारान्तस्य अनेकाचः अङ्गस्य यणादेशो भवति। अत्र यणादेशः एरनेकाचो इत्यस्मात् एरनेकाचे एरनेकाचः इति सूत्रेण भवति। इदानीम् इकारान्तमङ्गमस्ति वा? दीधि। अनेकाच् अस्ति वा? अस्ति। संयोगः पूर्वे वर्तते वा? इकारात् पूर्वं संयोगः वर्तते वा? न वर्तते। असंयोगपूर्वः इकारः, असंयोगपूर्वः इकारः अनेकाच्। तादृशस्य अङ्गस्य किं भवति? यणादेशो भवति। यणादेशो। दीध्यनम् अवगतं वा? एवमेव आवेव्यकः इत्यत्रापि
अत्र वेविङ् इति धातुः नुल् प्रत्ययः नुल् त्रिचो इति सूत्रात् नुल् प्रत्यये परे णित्वात् वृद्धिः प्राप्नोति केन सूत्रेण अचोनीति अचोयिणीति इति अचोयिणीति इति अचोयिणीति इति वृद्धिः प्राप्नोति तस्य वृद्धेः निषेधः क्रियते तस्य वृद्धेः निषेधः क्रियते निषिद्धे सति किं भवति वेवी इत्येव भवति वेवै इति न भवति वेवी इत्येव भवति पुनः अत्रापि यणादेशः प्राप्नोति तं बाधित्वा यङ् प्राप्नोति तमपि बाधित्वा पुनः यण एव भवति अवगतं वा अस्य सूत्रस्य किमर्थं पृथक्करणं कृतं सूत्रकारेण इदमपि सूत्रं क्निति च इत्यत्रैव निर्दिशति चेत् तर्हि को वा दोषः स्यात् इदं सूत्रं किमर्थं पृथक् कृतं क्निति च दीधी वेवीटाम् इति पृथक् पृथक् सूत्रं किमर्थं कृतम् इति चेत् तत्र कारणं वर्तते तथा न पूर्वं यत् सूत्रम् आसीत् तत् कुत्र प्राप्तस्य गुणस्य कुत्र प्राप्तस्य वृद्धेः निषेधं करोति इक्स्थाने प्राप्तस्य एवं इत्युक्ते इको गुणवृद्धि इति परिभाषा यत्र गच्छति तत्रैव निषेधसूत्रं क्निति च इति सूत्रमपि गच्छति अत्र आवेव्यकः इत्यत्र पश्यन्तु अत्र इको गुणवृद्धि इति परिभाषा सञ्चरति वा वृद्धिप्रसङ्गे केन सूत्रेण वृद्धिः अत्र अचोयिणीति इति सूत्रेण अचोयिणीति है न अच्स्थाने वृद्धिः इक्स्थाने वृद्धिः नास्ति तथापि निषेधः इष्यते अत्र अवगतं वा अस्थानिकायाः वृद्धेरपि निषेधं करोति इदं सूत्रं यदि पूर्वस्मिन् सूत्रे अस्यापि अंशः तत्रैव सङ्गृहीतं स्यात् तर्हि एकमेव सूत्रं कुर्यात् क्निति दीधी वेवीटाञ्च इति एवमेव कुर्यात् तर्हि किं भवेत् इति चेत् सर्वं यत्र इक्स्थाने यत्र वृद्धिः इक्स्थाने यत्र गुणः तत्रैव गुणवृद्धिनिषेधः इति स्यात् इदानीं पृथक् सूत्रकारणात् किं भवति इकः इति परिभाषा नोपतिष्ठते अत्र इकः इति अनुवृत्तिर्नास्ति अत्र दीधीवेव्योः येन केन निमित्तेन यत्र वृद्धिर्भवति तत्सर्वम् अत्र निषिध्यते इक् परिभाषा वा भवतु अच् परिभाषा वा भवतु यत्किंचित् वा भवतु तत्र वृद्धिः न भवति गुणोऽपि न भवति अवगतं वा कण्णिताश्वः इदम् उदाहरणं समापयामः कण् इति धातुः लुट्लकारः अनद्यतने लुट् इति सूत्रेण भविष्यत्काले कीदृशे भविष्यति अनद्यतने भविष्यति अद्यतनं नास्ति यद् जो आज का नहीं है अद्यतनं नास्ति यत् तस्मिन् भविष्यति काले लुट्लकारः भवति कण् लुट् इति भवति तदनन्तरं लुट्लकारस्य आदेशः भवति तिप् तस्मिन् परे स्यतासी लृलुटोः इति सूत्रेण तास् प्रत्ययः तास् आदेशः भवति स्य इति आदेशः लृट् लकारस्य तास् आदेशः लुट् लकारस्य स्य तासी लृ लुटोः लुट् लकारस्य स्थाने लुट् लकारे परतः किं भवति तास् प्रत्ययः मध्ये भवति कण् तास् तिप् इति अस्ति इदानीं लुटः प्रथमस्य डारो रसः इति तास् इत्यस्य स्थाने डा इति आदेशः भवति तास् परतः डा प्रदर्शितं वस्तुतः तास् इत्यस्य स्थाने डा सारी तिप् इत्यस्य स्थाने डा क्षम्यतां तिप् इत्यस्य स्थाने डा तास् इति तथैव अस्ति तास् इत्यस्य पुनः इडागमोऽपि भवति तास् प्रत्ययः आर्धातुकसंज्ञकः आर्धातुकसंज्ञकत्वात् इडागमोऽपि भवति कण् इट् तास् डा इति स्थितिः इट् इति आगमस्य इकारः अवशिष्यते कण् इ तास् डा इत्यस्य किम् अवशिष्यते डित्वसामर्थ्यात् दभस्यापि डेर् लोपः न डा इत्यस्य किम् अवशिष्यते टुटु इति न आकारः
डकारः लुप्यते, आकारः अवशिष्यते। इदानीम् अयम् आकारः डित् अस्ति, अस्ति वा? अस्मिन् डिति परे किं भवति? डित् करणं किमर्थं? डित् इति डकारस्य इत्संज्ञाकरणे किं प्रयोजनं? डिति परतः किं भवति? तेः इति सूत्रं वर्तते। तेः इति सूत्रं कुत्र अस्ति? भसंज्ञायाः अधिकारे वर्तते। भसंज्ञाधिकारे तत् सूत्रं वर्तते। भसंज्ञकस्य टिभागस्य लोपः भवति कदा? डिति परतः, डित् प्रत्यये परतः। डित् प्रत्यये परे टिभागस्य, अङ्गस्य टिभागस्य लोपः भवति। अत्र अभस्यस्य कथं भवति? हाँ, इदानीं भसंज्ञा कुत्र भवति? यचिभम्। तत्र कः विषयः? यकारादौ अजादौ कीदृशे? स्वादिषु इति उच्यते। इदं स्वादि मध्ये अस्ति वा? नास्ति। अतः अभस्यापि भसंज्ञकः नास्ति। तथा अपि यत्र भसंज्ञा भवति तत्र तु सुतरां सिद्ध्यति टिलोपः। यत्र भसंज्ञा नास्ति तत्रापि यदि डित् करणं करोति, डकारः इति क्रियते, तर्हि डिति परतः भसंज्ञकस्य अभसंज्ञकस्य उभयोरपि लोपः भवति, इति भागस्य लोपः भवति। डिति परतः अभस्य अपि तेः लोपः भवति इति इदं वार्तिकम्। तेन डिति परतः, डित् कः अत्र? आकारः। डा इत्यत्र आकारः डित्। तस्मिन् परतः टिभागः कुत्र वर्तते? तास् इत्यत्र आस्, तास् इत्यस्य आस् भागः टिभागः, तस्य लोपः भवति। अरे डिति परतः टिभागः लोपः जायते कुत्र? भसंज्ञायां खलु इति चेत् अभस्यापि लोपः भवति। भसंज्ञा यस्य नास्ति तस्यापि लोपः भवति। डिति परतः अभस्यापि तेः लोपः भवति इति। किं जातम्? आस् भागस्य लोपः जातः। इदानीं किं किम् अवशिष्टं? कण्, इ, क, आ इति। इदानीम् आ इति प्रत्ययः, तस्मिन् परतः किं किम् अङ्गं? कियत् पर्यन्तम् अङ्गं? ककारादारभ्य तकारपर्यन्तम् अङ्गम् अस्ति वा? इदानीम् अङ्गस्य उपधायां किमस्ति? इकारः। इकारः। लघु अस्ति वा? लघु। इक्संज्ञकोऽपि अस्ति वा? पुगन्त लघूपधस्य च इति गुणस्य प्रसङ्गः अस्ति वा? प्राप्नोति। गुणप्राप्तिः अस्ति अत्र। आकारे परे उपधाभूतः इकारः अस्ति इति कारणेन, लघुसंज्ञकश्च अस्ति इति कारणेन अस्य गुणप्राप्तिर्भवति। तं निषिध्यति इदानीं। तस्य निषेधः इदानीं क्रियते, गुणस्य निषेधः क्रियते। दीधि वेवि इटाम्। इट् प्रत्यय इडागमस्य किं न भवति? गुणो न भवति इति कृत्वा गुणनिषेधः जायते। कण् न तु कणेता इति रूपं नास्ति अत्र, कणिता इत्येव रूपम्। अवगतं वा? अवगतम्। आकारे परे उपधाभूतस्य इटः इकारस्य लघूपधगुणः प्राप्नोति, अनेन सूत्रेण निषिध्यते। तेन कणिता करणिता इति रूपम्। अवगतं वा? अस्तु। दीधि वीवितां सम्पन्नं, सूत्रं सम्पन्नं भवतु। पूर्णं जातं वा? हाँ? पूरा हो गया दीधि वेविटां? हाँ, दीधि वेविटां पूरा हो गया। संपूर्णं जातं। शब्दस्य अर्थः कः? असनम् उपवेशनम्। असनं वा? असनम् उपवेशन। अस उपवेशने इति।
आसनम् उपवेशनं तदेव आदिवृद्धिः कृत्वा आसनम् आसनम् इति उच्यते लिफ्ट् किल आसनं लिट् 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 आङ् पूर्वस्य असनम् आसमन्तात् उपविशति इति आसनम् एवं नाम आसनस्य उपरि इतः अपि उपवेष्टुं शक्यते ततः अपि उपवेष्टुं शक्यते आसमन्तात् उपविशन्ति जनाः इति आसनम् अवगतं वा